पुराहयग्रीवमहासुरेण षष्टान्तरान्तोद्यदकाण्डकल्पे निद्रोन्मुख ब्रह्म मुखाधृतेषु वेदेष्वधित्स किल मत्स्यरूपम् पुराहयग्रीवमहासुरेण षष्टान्तरान्तोद्यदकाण्डकल्पे निद्रोन्मुख ब्रह्म मुखाधृतेषु वेदेष्वदित्स किल मत्स्यरूपम् पुराहयग्रीवमहासुरेण षष्टान्तरान्तोद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वदित्स किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलाधिभर्तुः नदी जले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिता कृतिस्त्वम् अदृश्यथा कश्चन बालमीनः सत्यव्रतस्य द्रमिलाधिभर्तुः नदी जले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिता कृतिस्त्वम् अदृश्यथा कश्चन बालमीनः सत्यव्रतस्य द्रमिलाधिभर्तुः नदी जले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिता कृतिस्त्वम् अदृश्यथा कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य क्षिप्तं जले त्वां चकितं विलोक्य मिन्ये भूपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपम्
स्वल्पैरहो भिक्कलशीं च कूपम् स्वल्पैरहो भिक्कलशीं च कूपम् स्वल्पैरहो भिक्कलशीं च कूपम् वापीं सरश्चानशिषे विभो त्वम् वापीं सरश्चानशिषे विभो त्वम् वापीं सरश्चानशिषे विभो त्वम् वापीं सरश्चानशिषे विभो त्वम् क्षिप्तं जले त्वां चकितं विलोक्य क्षिप्तं जले त्वां चकितं विलोक्य निन्ये भूपात्रेण मुनिस्वगेहम् निन्ये भूपात्रेण मुनिस्वगेहम् स्वल्पैरहो भिक्कलशीं च कूपम् स्वल्पैरहो भिक्कलशीं च कूपम् वापीं सरश्चानशिषे विभो त्वम् वापीं सरश्चानशिषे विभो त्वम् क्षिप्तं जले त्वां चकितं विलोक्य निन्ये भूपात्रेण मुनिस्वगेहम् स्वल्पैरहो भिक्कलशीं च कूपम् वापीं सरश्चानशिषे विभो त्वम् योग प्रभावात् भवदाज्ञयैव योग प्रभावात् भवदाज्ञयैव योग प्रभावात् भवदाज्ञयैव योग प्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् नीतस्ततस्त्वं मुनिना पयोधिम् नीतस्ततस्त्वं मुनिना पयोधिम् नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् पृष्टो मुना कल्पदिदृक्षुमेनम् पृष्टो मुना कल्पदिदृक्षुमेनम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः सप्ताहमास्वेति वदन्नयासीः सप्ताहमास्वेति वदन्नयासीः सप्ताहमास्वेति वदन्नयासीः योग प्रभावात् भवदाज्ञयैव योग प्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्नयासीः सप्ताहमास्वेति वदन्नयासीः योग प्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्टो मुना कल्पदिदृक्षुमेनम् सप्ताहमासे दिवदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधार प्राप्ते त्वदुक्ते हनिवारिधार प्राप्ते त्वदुक्ते हनिवारिधार प्राप्ते त्वदुक्ते हनिवारिधार परिप्लुते भूमितले मुनीन्द्रः परिप्लुते भूमितले मुनीन्द्रः परिप्लुते भूमितले मुनीन्द्रः परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण् सप्तर्षिभिः सार्धमपारवारिण् सप्तर्षिभिः सार्धमपारवारिण् सप्तर्षिभिः सार्धमपारवारिण् युद्घूर्णमानः शरणं ययौ त्वाम् युद्घूर्णमानः शरणं ययौ त्वाम् युद्घूर्णमानः शरणं ययौ त्वाम् युद्घूर्णमानः शरणं ययौ त्वाम् प्राप्ते त्वदुक्ते हनिवारिधार प्राप्ते त्वदुक्ते हनिवारिधार परिप्लुते भूमितले मुनीन्द्रः परिप्लुते भूमितले मुनीन्द्रः सप्त
सप्तर्षिभिः सार्धमपारवारिण् युद्घूर्णमानः शरणं ययौ त्वाम् प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण् युद्घूर्णमानः शरणं ययौ त्वाम् धरां त्वदादेशकरीमवाप्ताम् धरां त्वदादेशकरीमवाप्ताम् नौरूपिणी मारुरुहुस्तदाते नौरूपिणी मारुरुहुस्तदाते तत्कम्पकम्प्रेषु च तेषु भूयः तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् धरां त्वदादेशकरीमवाप्ताम् नौरूपिणी मारुरुहुस्तदाते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् धरां त्वदादेशकरीमवाप्ताम् नौरूपिणी मारुरुहुस्तदाते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृतिं योजन लक्षदीर्घाम् दधानमुच्चैस्तरतेजसं त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणी बबन्धुः झषाकृतिं योजन लक्षदीर्घाम् दधानमुच्चैस्तरतेजसं त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणीं बबन्धुः झषाकृतिं योजन लक्षदीर्घाम् दधानमुच्चैस्तरतेजसं त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणीं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान्
प्रदर्शयन् विश्वजगद्विभागान् प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन संस्तूयमानो नृवरेण तेन संस्तूयमानो नृवरेण तेन संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः ज्ञानं परं चोपदिशन्नचारीः ज्ञानं परं चोपदिशन्नचारीः ज्ञानं परं चोपदिशन्नचारीः आकृष्टनौको मुनिमण्डलाय आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः ज्ञानं परं चोपदिशन्नचारीः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्त मुनीन् पुरोवत् कल्पावधौ सप्त मुनीन् पुरोवत् कल्पावधौ सप्त मुनीन् पुरोवत् कल्पावधौ सप्त मुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपंतम् प्रस्थाप्य सत्यव्रतभूमिपंतम् प्रस्थाप्य सत्यव्रतभूमिपंतम् प्रस्थाप्य सत्यव्रतभूमिपंतम् वैवस्वताख्यम् अनुमादधानः वैवस्वताख्यम् अनुमादधानः वैवस्वताख्यम् अनुमादधानः वैवस्वताख्यम् अनुमादधानः क्रोधादयग्रीवमभिद्रुतो भूः क्रोधादयग्रीवमभिद्रुतो भूः क्रोधादयग्रीवमभिद्रुतो भूः क्रोधादयग्रीवमभिद्रुतो भूः कल्पावधौ सप्त मुनीन् पुरोवत् कल्पावधौ सप्त मुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपंतम् प्रस्थाप्य सत्यव्रतभूमिपंतम् वैवस्वताख्यम् अनुमादधानः वैवस्वताख्यम् अनुमादधानः क्रोधादयग्रीवमभिद्रुतो भूः क्रोधादयग्रीवमभिद्रुतो भूः कल्पावधौ सप्त मुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपंतम् वैवस्वताख्यम् अनुमादधानः क्रोधादयग्रीवमभिद्रुतो भूः स्वत्तुङ्गशृङ्गक्षतवक्षसन्तम् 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 निपात्य दैत्यम् निगमान् गृहीत्वा निपात्य दैत्यम् निगमान् गृहीत्वा निपात्य दैत्यम् निगमान् गृहीत्वा निपात्य दैत्यम् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः विरिञ्चये प्रीतहृदे ददानः विरिञ्चये प्रीतहृदे ददानः विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः प्रभञ्जनागारपते प्रपायाः प्रभञ्जनागारपते प्रपायाः प्रभञ्जनागारपते प्रपायाः
तुंग श्रृंग क्षत वक्ष संतम स्वस्तुंग श्रृंग क्षत वक्ष संतम निपात्य दैत्यम निगमा गृहीत्वा निपात्य दैत्यम निगमा गृहीत्वा विरिंचये प्रीत हृदे ददानः विरिंचये प्रीत हृदे ददानः प्रभञ्जनागार पते प्रपायाः प्रभञ्जनागार पते प्रपायाः स्वतुंग श्रृंग क्षत वक्ष संतम निपात्य दैत्यम निगमान गृहीत्वा विरिञ्चये प्रीत हृदे ददानः प्रभञ्जनागार पते प्रपायाः।